नमो भगवते वासुदेवाय। तृतीयस्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमद् यद्वा अयं मन्द्रकृद् वो भगवानखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसंस्कृतम्। राजोवाच कुत्र क्षत्तुर्भगवता मैत्रेयेणास सङ्गमः कदा वा सह संवाद एतद्वर्णयन प्रभो। न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्न साधुवादोपबृंहितः। सूत उवाच स एव ऋषिवर्योऽयं पृष्टो राज्ञौ परीक्षिता प्रत्याहतं सम्बुहवतु प्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राजस्वसुतान् साधून् पृश्नन धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेशलाक्षा भवने ददाह। यदा सभायां कुरुदेव देव्याः केशाभिमर्शं सुतकर्मगर्ह्यं न वारयामास नृपस्नुषायाः श्वासैर्हरन्द्या कुजकुङ्कुमानि। द्युते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न यादच्छदात् समयेन दायं तमोजुषाणो यदजातशत्रोः। यदा च पार्थ प्रहितः सभायां जगद्गुरुत्यानि जगाद कृष्णः न तानि पुंसाममृतायनानि राजोरुमयने क्षतपुण्यलेशः। यदोपकूतो भवनं प्रविष्टो मन्द्राय पृष्ट किल पूर्वजनेन अधाक तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदूरिकं वदन्ति अजातशत्रो प्रदियच्छदायं तितिक्षदो दुर्विहशं तवागः सखानुजो यत्र वृकोरदाहिः श्वसञ्जुषाद्यत्वमलं बिभेषि पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतावान् शतिचिदेव देवः आस्ते स्वपुर्यां यदुदेव देवो विनिर्जिताशेन नृदेवदेवः स एष दोषः पुरुषद्विधाडसे गृहान् प्रविष्टो यमपत्यमत्यां पृश्नासि कृष्णाद्विमुखा गतश्री त्यजाश्वसैवं कुलकौशलाय इत्युच्चिवांस्तत्र सुयोधधेन प्रवृद्धकोपस्फुरितादरेण अस्कृत्य सस्पृहणीयशीलः क्षत्ता सकर्णानुजनः सौबलेन कयेन मत्रोपजुहाव जिह्मं दास्यासुदं यद्बलिनैव पुष्टः तस्मिन् प्रतीपपरिकृत्य आस्ते निर्वास्यतामाशु पुराश्वसानः स इत्थं त्युल्बणकुर्णबाणैर्भ्रातुः पुरो मर्सुदाडितोऽपि स्वयं दाधुर्द्वारि निधाय मायां गदव्यधो यादुरुमानयानः स निर्गतकौरवपुण्यलब्धो जगाहव्या तीर्थपदपदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्या पवनाद्रिकुञ्जे श्वपङ्गते येषु सरिसत्सरस्सु अनन्दिलिङ्गैः समलं कृतेषु चचार तीर्थायतनेष्वनन्यः गाम्पर्यडन्मेध्य विविक्तवृत्ति सदा प्लुप्तो दशयनो वधूदक अलक्षितस्वैरवधूतवेषो व्रतानि चैरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद् गतवान् प्रभासं तावच्च शासक्षितिमेकचक्रम् एकातपत्रामजितेन पार्थः तत्रादशुश्राव सुहृद्विनष्टिं वनं यथा वेणुजवह्नि संश्रयं संस्पर्धया दग्धमधानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीं तस्यां त्रिदश्यो सनसो मनोज्ञ पृत्वोरदाग्नेरसितस्य वायोः तीर्थं सुदासस्य गवान् गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे अन्यानि चैह द्विजदेवदेवैः कृतानि नानायतानि विष्णोः प्रत्यङ्गमुख्याङ्गितमन्दिराणि
यदर्शनात् कृष्णमनुस्मरन्ति ततस्त्वदिव्रजसुराष्ट्रमद्मृद्धं सरीमत्स्यान् कुरुजाङ्गलाञ्च कालेन तावद्यमुनान्मुपेत्य तत्रोधवं भागवतं ददर्श स वासुदेवानुचरं प्रशान्तं बृहस्पते प्राक्तनयं प्रतीतम् आलिङ्ग्य गाढं प्रणयेन भद्रं स्वानामपृच्छद् भगवत्प्रजानां कच्चित् पुराणौ पुरुषौ स्वनाभ्य पात्मानुवृत्त्येक किलावतीर्णौ आसाद ऊर्व्या कुशलं विधाय कृतक्षणौ कुशलं शूरगेहे कच्चित् कुरूणां परसुहृन्नो भामः स आस्ते सुगमङ्गझौरीः यो वै स्वसृणां पितृवद्ददाति वरान् वदान्यो वरतर्पणेन कच्चिद्वदूदादिपदिद्युदानुं प्रत्युग्न आस्ते सुगमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादितर्गे कच्चित् सुखं सात्वदवृष्णिभोज दाशाककाणामदिवस्यास्ते यमभ्यक्षिच्छद पत्रनेत्रो निपासनाशां परिहृत्य दूरात् कच्चिद्ददे सौम्य सुदस्सदृक्ष आस्ते गृणीरथिनां साधु साम्बकाम् आसूदयं जाम्बवधिव्रताढ्यां देवङ्गुकं यो विगया धृतोऽग्रे क्षेमं च कच्चिद्युयुधान आस्ते यः फाल्गुणा लब्धधनुरहस्यः लेभेञ्च साधोक्षज सैव एव गतिं तदीयां यदिभिर्दुरापां कच्चिद्बुधस्वस्त्यनमीव सास्ते श्वत्वल्पुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपुंस च्वष्टेष्टद प्रेम विभिन्न दैर्यक कच्चिच्छिवं देवगभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवं त्रयी यदा यज्ञविधानमर्थम् अप्पिस्विदास्ते भगवान् सुखम्बो यस्वास्त्वदां कामदुःखो निरुद्धः यमामनन्ति स्मः शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वम् अप्पिस्विदन्ये च निजात्मदैव अनन्यवृत्त्या समनुव्रताये हृदि सत्यात्मजचारुदेष्ण गदादय स्वस्ति चरन्ति सौम्यम् अपि स्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्म परिपाति सेतुम् दुर्योधनोऽतप्यदयत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्यां किं वा कृताक्वेशविकलमक्ष्यमक्षि भीमो किव दीर्घमदं विमुञ्जत् यस्यां कृपादं रणभूर्णसेगे मार्गं ददायाश्चरतो विचित्रं कच्चिद्यशोदारदयूधपानां गाण्डीवदन्योपरतातिरास्ते अलक्षितो यच्चरकूडगूढ माया किरातो गिरिशस्तुतोष यमाबुधस्त्विनयन्वपार्थाय पार्थैव वृद्धौ पक्ष्मभिक्षरीणवः रमेद उद्दाय मृदे स्वरिस्तं पारात् सुपर्णवाविव वृज्जिवक्त्रात् अहो पृथापि त्रियतेभ्यगार्थे राजर्षिवर्येण विलोपितेन यस्त्वेकवीरो धीरतो विजित्ये धनुर्द्वितीय कुक्षुभक्षचक्रां सौम्यानुशोचे तददपदन्दं भ्रातरः परेदाय विदृद्रुकेय निर्यापितो येन सुहृत्स्वपुर्या अहं स्वपुत्रान् स्वमनुव्रतेन शोकं हरेर्मर्त्य विडम्बनेन दृशो नृणां चालयदो विदादुः नान्योपलक्ष्य पदवीं प्रसाद चरामि पश्यन् गतविस्मयोऽत्र न्यूनं नृपाणां त्रिमदोत्पदानां महिमुहुञ्जालयदां च मुभिः वदात् प्रपन्नाति जिगीर्षयेषु उप्यक्षैकाखं भगवान् करूणाम् अजस्य जन्मोत्पदनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसां नन्वद्रता कोर्हदिदेहयोगं परो गुणानामुद कर्मतन्त्रं तस्य प्रपन्ना किल लोकपानाम् अवस्थिता नाम शासने स्वे अर्थाय जातस्य यदुष्वजस्य वार्तां सखे कीर्तय तीर्थकीर्ते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोध संवादे प्रथमोऽध्यायः। नारायण अखिल गुरु भगवन् नमस्ते।